श्री गणेशाय नमः। श्री गणेशाष्टकम्। गणपति परिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य श्रीष्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमिलितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसस्तं सबलकुटिलशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिदक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं
वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं ददति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य श्रीष्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमिलितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसस्तं सबलकुटिलशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिदक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं ददति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य श्रीष्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमिलितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसस्तं
चित्तसस्तं सबलकुटिलशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिदक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य श्रीष्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमिलितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसस्तं सबलकुटिलशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिदक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं
गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य श्रीष्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमिलितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसस्तं सबलकुटिलशुण्डं चैकतुण्डं वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिदक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते।